ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेवहि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेवहि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेवहि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेवहि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेवहि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेवहि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेवहि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेवहि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेवहि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेवहि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेवहि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेवहि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेवहि ॐ
लोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्येनमस्येत् प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्येनमस्येत् प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्येनमस्येत् प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्येनमस्येत् प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्येनमस्येत् प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्येनमस्येत् प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्येनमस्येत् प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्येनमस्येत् प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्येनमस्येत् प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्येनमस्येत् प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्येनमस्येत् प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्येनमस्येत् प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्येनमस्येत् प्रातरेव हि ॐ रोचनं चंदनं हेम
मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं
गुरुमग्निं रविं पश्येन्नमस्येत् प्रातरेव हि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्येन्नमस्येत् प्रातरेव हि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्येन्नमस्येत् प्रातरेव हि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्येन्नमस्येत् प्रातरेव हि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्येन्नमस्येत् प्रातरेव हि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्येन्नमस्येत् प्रातरेव हि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्येन्नमस्येत् प्रातरेव हि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्येन्नमस्येत् प्रातरेव हि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्येन्नमस्येत् प्रातरेव हि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्येन्नमस्येत् प्रातरेव हि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्येन्नमस्येत् प्रातरेव हि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्येन्नमस्येत् प्रातरेव हि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्येन्नमस्येत् प्रातरेव हि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं
पश्येनमस्येत् प्रातरेव हि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्येनमस्येत् प्रातरेव हि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्येनमस्येत् प्रातरेव हि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्येनमस्येत् प्रातरेव हि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्येनमस्येत् प्रातरेव हि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्येनमस्येत् प्रातरेव हि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्येनमस्येत् प्रातरेव हि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्येनमस्येत् प्रातरेव हि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्येनमस्येत् प्रातरेव हि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्येनमस्येत् प्रातरेव हि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्येनमस्येत् प्रातरेव हि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्येनमस्येत् प्रातरेव हि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्येनमस्येत् प्रातरेव हि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्येनमस्येत्
प्रातरेमहि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेमहि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेमहि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेमहि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेमहि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेमहि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेमहि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेमहि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेमहि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेमहि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेमहि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेमहि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेमहि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरेमहि। ॐ
लोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निन्द्रविं पश्येन्नमस्येत् प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निन्द्रविं पश्येन्नमस्येत् प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निन्द्रविं पश्येन्नमस्येत् प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निन्द्रविं पश्येन्नमस्येत् प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निन्द्रविं पश्येन्नमस्येत् प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निन्द्रविं पश्येन्नमस्येत् प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निन्द्रविं पश्येन्नमस्येत् प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निन्द्रविं पश्येन्नमस्येत् प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निन्द्रविं पश्येन्नमस्येत् प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निन्द्रविं पश्येन्नमस्येत् प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निन्द्रविं पश्येन्नमस्येत् प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निन्द्रविं पश्येन्नमस्येत् प्रातरेव हि ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निन्द्रविं पश्येन्नमस्येत् प्रातरेव हि ॐ रोचनं चंदनं हेम
मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरे वहि। ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरे वहि। ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरे वहि। ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरे वहि। ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरे वहि। ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरे वहि। ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरे वहि। ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरे वहि। ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरे वहि। ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरे वहि। ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरे वहि। ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरे वहि। ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं गुरुमग्निं रविं पश्ये नमस्ये प्रातरे वहि। ॐ रोचनं चंदनं हेम मृदंगं दर्पणं मणिं
गुरुमग्निं रविं पश्येन्नमस्येत् प्रातरेव हि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्येन्नमस्येत् प्रातरेव हि। ॐ रोचनं चन्दनं हेम मृदङ्गं दर्पणं मणिं गुरुमग्निं रविं पश्येन्नमस्येत् प्रातरेव हि।